अस्तु पृच्छतु। प्रत्ययाकृते ग्रहणे प्रत्ययस्यैव ग्रहणम् इति परिभाषा न स्यात्। तर्हि राजकुमारी इत्यत्र तदन्तनियमेन तदादिनियमः भवति तदादिनियमः भवति चेत् सौकर्यं खलु। तदादिनियमो नास्ति, द्रष्टुः कः आशयः, तदादिनियमो न स्यादित्येव खलु आपत्तिः कृता। अस्ति चेत् तदादिनियमो नास्ति चेदेव तत्र दोषः आगतः, अस्ति चेत् सौकर्यमेव। तदेव राजकुमारी इत्यत्र एकः विशेषः परिभाष्यते शेखरे उक्तः। प्रत्यासत्या यस्य समुदायस्य स्त्री प्रत्यान्तत्वमानेयं तदर्थं प्रति अनुपसर्जनत्वमेव एतत् परिभाषा प्रवृत्तौ निमित्तम्। तेन अतिराजकुमारी इत्यादौ राजकुमारी शब्दार्थस्य अतिशब्दार्थं प्रत्युपसर्जनत्वेपि तदर्थं प्रति अनुपसर्जनत्वात् तदादिनियमाभावेन तस्वविधिः। अतिकुमारी शब्दं स्वीकृत्य विचारः कृतः। अतः यदर्थं प्रति तस्य उपसर्जनत्वमानेयं भक्तिः तथैव स्त्रीप्रत्य यस्य समुदायस्य स्त्रीप्रत्यान्तत्वमानेयं तदर्थं प्रति अनुपसर्जनत्वमेव एतत् परिभाषा प्रवृत्तो निमित्तम्। तत्र राजकुमारी शब्दः अस्ति, अत्र तु प्रयुक्तशब्दः केवल राजकुमारी शब्दः, अतः सः कुमारी शब्दस्य अर्थस्य षष्ठीतत्पुरुषः इति कृत्वा उत्तरपदार्थप्राधान्यमस्ति इति कृत्वा अनुपसर्जनत्वमस्ति इति कृत्वा अत्र तदादिनियमसत्त्वे किमपि बाधं न। अत्र न अतिराजकुमारी शब्देपि अस्ति इति वदति। राजकुमारी शब्दे अस्ति एव अतिराजकुमारी, अतः राजकुमारी शब्दे इत्यत्र तदादिनियमः अस्ति इत्यत्र विवादः एव नास्ति। अतिराजकुमारी शब्दान्तर्भूतराजकुमारी शब्दस्यापि अस्ति चेत् केवलं राजकुमारी शब्दः यत्र प्रयुज्यते तत्रापि षष्ठीतत्पुरुषः उत्तरपदार्थप्राधान्यम् अनुपसर्जनमेव तत्। अनुपसर्जन स्त्री प्रत्यय परिभाषायाः विषयते एव नास्ति चेत् क्लेशः एव नास्ति, तदादिविधिर्भवति। तत्र तद्व्याप्यधर्माणामिति तत्र कुमारशब्दस्य प्रातिपदिकत्वं वर्तते, तस्य व्याप्यधर्माणां सर्वत्र द्वयं नापेक्षते। अतएव अयस्कुम्भी इत्युक्तं मूलकारेणेव उक्तं। तत्र मनोरमायां कुमारयति अयस्कुम्भी इति प्रयोजनं दर्शितं। तत्र कुम्भशब्दम् उच्चार्य तत्र प्रातिपदिकोद्देश्यकं कार्यं नास्ति। कुम्भशब्दे परे अतः अकारान्तस्य अतः कृकमि कंस कुम्भपात्र कुशाकर्णी स्वरव्ये स्यात् ततः परस्य विसर्गस्य सत्त्वमुक्तम् अयस्कुम्भी इति। कुम्भशब्दः कः? प्रातिपदिकविशेषग्रहः। कुम्भशब्दस्य प्रातिपदिकविशेषत्वेन स्वीकारः कर्तव्यः। तस्मिन् परेपि तत्र प्रातिपदिकविशेषे कुम्भ इत्यस्मिन् विद्यमानः धर्मः कः? कुम्भत्वरूपो धर्मः। सः कुम्भत्वरूपो धर्मः कुम्भत्वरूपं धर्मं निमित्तीकृत्य प्रवृत्तं कार्यं सत्त्वं तद् कुम्भीशब्दे परेपि भवति इत्यर्थः। प्रातिपदिकसामान्यग्रहणम् इत्यस्य कोऽर्थः? प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च इति, अथवा सर्वप्रातिपदिकेभ्यः क्विद्वा वक्तव्यः इति वार्तिकैः प्रातिपदिकम् इति शब्दम् उच्चार्य तदुद्देशेन यानि कार्याणि विहितानि तत् प्रातिपदिकसामान्येन विहितानि कार्याणि इत्यर्थः। तान्यपि कार्याणि अतिदेशात् सिद्ध्यन्ति। प्रातिपदिकविशेषं स्वीकृत्य यानि कार्याणि उक्तानि तान्यपि अतिदेशात् सिद्ध्यन्ति इति परिभाषायाः प्रयोजनत्वेन दर्शितम्। प्रातिपदिकत्वम् इति व्यापको धर्मः, तद् व्याप्यो धर्मः कुम्भत्वादिरूपो धर्मः। तन्निमित्तकानि यानि कार्याणि तानि सर्वाण्यपि कार्याणि अतिदिश्यन्ते इत्यर्थः। कुमार इत्यस्य यः धर्मः वर्तते कुमारी इत्यत्रापि अतिदिश्यते, परन्तु राजकुमारी इत्यत्र अतिदिष्टुं न शक्यते। राज्ञः कुमारी इत्यस्मिन् विक्रियते। सत्यं। कुतः तत् उक्तं खलु कुमारशब्दाद् वयसि प्रथमे इत्यनेन ज्ञि प्रत्ययः कृतः। सत्यां प्रातिपदिकसंज्ञायामेव तत्र वयसि प्रथमे इत्यनेन ज्ञि भवति।
ञीप् अवगतं खलु ञन्तस्य प्रातिपदिकत्वं नास्ति परन्तु ञन्तस्य ञीप् प्रत्ययस्य उद्देश्यं किं प्रातिपदिकमेव खलु अतः प्रातिपदिकत्वम् अस्ति इति कृत्वैव तत्र ञीप् प्रत्ययो जातः अतः प्रातिपदिकात् प्रागेव तत्र विद्यमानः धर्मः कः प्रातिपदिकत्वरूपो धर्मः अतः तादृश तत्र इदानीं तत्र अतिदेशस्य अपेक्षा नास्ति इति कृत्वा परन्तु इदानीं किं पृष्टं वयसि प्रथमे इत्यनेन कुमारी शब्दे निष्पादिते तादृशकुमारी शब्देन राजन् शब्देन समासे राजकुमारी इति शब्दे निष्पन्ने तत्र लिङ्गविशिष्टपरिभाषा कार्यं न करोति इत्युक्तं कुतः तत्र ङीप् प्रत्ययं मुक्त्वा यः राजकुमारशब्दः तस्मिन् प्रातिपदिकत्वं नास्ति पुंलिङ्गे यः राजकुमारशब्दः तस्मिन् प्रातिपदिकत्वमस्ति इदानीं राजकुमारी शब्दान्तर्भूतराजकुमारशब्दः स्वीकर्तव्यः स च निरर्थकः तदपि उक्तं दृष्टामाला इति एकः शब्दः स्वीकृतः दृष्टामाला इति कुतः दृष्टामाला इत्यत्रापि द्वितीयमालशब्दः मालशब्दात् स्त्रीप्रत्ययः अस्ति खलु दृष्टामाला इति मया समासः उक्तः अत्रापि समुदायस्य व्यावृत्तिः फलमिति वक्तुं शक्यते परन्तु लिङ्गविशिष्टपरिभाषया अत्र दृष्टामाला आ इति विभागः कर्तव्यः परन्तु दृष्टामाला इति शब्दः लोके नैव अनुभूतः दृष्टशब्दस्य प्रकृतिः दृष्टशब्दः स तु अनुभूतः मालाशब्दस्य प्रकृतिः माला तदपि गणात् अवगतः दृष्टामाला इति एकः दीर्घान्तः एकः ह्रस्वान्तः सः शब्दः अस्ति वा द्वितीय टाप् प्रत्ययस्य प्रकृतित्वेन इदम् अनुभूतुं शक्यते वा तत्र प्रातिपदिकत्वं न अनुभूतं तद्वदेव इदम् इदानीं राजा कुमारः यस्याः सा राजकुमारी राजा कुमारः यस्याः राजकुमारी कथं भवति राजकुमारा इति भवति राजा कुमारः यस्याः राजा कुमारः किं भवति राजकुमारा तत्र आपत्तिरेव नास्ति यदि तस्यापि राजकुमारी इति रूपं चिन्त्यताम् राजा कुमारः यस्यास्त तत्र प्रथमं तस्य समासे बहुव्रीहिसमासे ङीष् प्रत्ययः कथं ङी प्रत्ययः त्रिषु अन्यतरः कथं भवति गौरादित्वात् पाठः कल्प्यते वा कुमारशब्दात् तत्र वयोवाचकं तु नास्ति राजा कुमारः यस्याः इत्युक्तौ तत्र ङीष् प्रत्ययस्य प्रसङ्गेनैव नास्ति वयोवाचकत्वं नास्ति इति कृत्वा ङीष् न भवति अकारान्तत्वात् किं कर्तव्यं टाप् कर्तव्यं तत्र परन्तु तत्र टाप् पूर्वं तत्रापि राजा कुमारः इत्युच्यते चेत् राजा कुमारः यस्य टाप् प्रत्ययस्य प्रकृतिभूतः तत्र तु तस्य प्रातिपदिकत्वमस्ति परन्तु किं कार्यं लिङ्गविशिष्टपरिभाषया किं सिद्ध्यति इति वक्तव्यं किमपि न सिद्ध्यति प्रयोजनं तत्र तु धर्मः दिश्यते सः तच्च रूपं प्रसिद्ध्यति राजा कुमारः यस्याः राजकुमारा इति शब्दः तत्तु अस्ति परन्तु तत्र वृत्तिधर्मस्य अतिदेशेन स्त्रीलिङ्गे भवता किं कर्तव्यं किमपि न कर्तव्यम् अन्यत् शङ्काकरणकाले सन्देहः न कर्तव्यः किमपि प्रष्टुं शक्यते कथनकाले भवतां जब सवाल पूछते हैं कुछ भी पूछ सकते हैं इसलिए शंका मत कीजिए पूछ लीजिए तत्र नियमशरीरं यदा अभवत् यत्र संघाते पूर्वभागापदम् उत्तरस्तु प्रत्ययो न तस्य चेत् भवति तर्हि समासस्यैव तत्र वृषण्वसुः इत्यत्र पूर्वभागपदं नास्ति इति कृत्वा तत् नास्ति इति नियमः नास्ति तर्हि पुनः दीक्षित वदति यत् अत्र इदम् अपि वक्तव्यं यत् प्रकृति प्रत्यय भावानापन्न संघातविषयको नियमोऽस्ति तत्र पूर्वविषये तो वृषण्वसुः इति नियमः न प्रवर्तते किन्तु प्रकृति प्रत्यय भावानापन्न संघात विषयकः इति किमर्थं न अतः मतलब पुनः किमर्थं कृतम् अर्थवत् समुदायानाम् अर्थवान् यो मतलब तदेव न ज्ञातं सम्यक् अर्थवान् समुदायः इति तु भाष्यकारेण तु भाष्यकारेण भवति समासग्रहणकृतनियमेन नियमद्वयमुक्तं नियमशरीरद्वयमुक्तं समासग्रहणं तु नियमार्थम् इत्यत्र कस्यापि विवादो नास्ति
नैयायिकस्यैव विवादः आसीत् सः विवादः परिहृतः समासग्रहणं नियमार्थं नियमार्थत्वे सिद्धे नियमशरीरं किं वक्तव्यम् इति चर्चा आगता तदर्थं कौमुदीकारेण द्वयं प्रदर्शितं कौमुद्याम् एकं मनोरमायां च अपरं च दर्शयित्वा एवं नियमशरीरमस्तु इत्युक्तं तदा दीक्षित शब्दरत्नकारः अपृच्छत् किमर्थं नूतनं कल्पयसि यत्र शास्त्रकारः भाष्यकाराः परमप्रमाणभूताः ते स्वयं नियमशरीरमेकं वदन्ति तं नियमशरीरं मुक्त्वा त्यक्त्वा अन्यत् शरीरान्तर मम इष्टमिति वक्तुं न शक्यते भाष्यकारैः दीक्षितापेक्षया भाष्यकारः प्राचीनः तैः एकं नियमशरीरमुक्तं तस्मिन् नियमशरीरे आपत्तिः कापि नास्ति तत् त्यक्त्वा यत्र सन्धाते पूर्वो भागः पदमिति किमर्थं तत्र दोषः अस्ति इति कृत्वा द्वितीयसूत्रानुकरणं तद्रीत्या आलोचनीयं तद् अस्माभिः किं कृतं मूलकारेण एकमुक्तं तर्हि तत् शब्दव्याख्याने अन्यत् किमर्थं वदति इति प्रष्टुः सः आशयो नास्ति भो त्वत्प्राचीनाः भाष्यकाराः भट्टोजिदीक्षितापेक्षया प्राचीनाः भाष्यकाराः तादृशैः भाष्यकारैः किं कृतम् अर्थवान् यः समुदायः तादृशसमुदायस्य चेत् भवति तर्हि समासस्यैव इति तैः नियमः कृतः तस्मिन् नियमे कश्चन दोषः अस्ति वा दोषो नास्ति चेत् तादृशं नियमशरीरं त्यक्त्वा यत्र सङ्घाते पूर्वभागः पदं यत्र उत्तरस्तु प्रत्ययो न इति नियमं प्रकल्प्य तत्रापि गवित्ययमाः इत्यत्र यथा दोषो भवति तादृशम् एकं प्रकल्प्य तर्हि इदं त्यज्यताम् तर्हि प्रकृतिप्रत्ययभावानापन्ना इति द्वितीये लक्षणे अनुधावनं कर्तव्यमिति भवन्तः कल्पयन्ति तद् वृथा खलु ततः प्राक् भाष्यकारैः यदुक्तं तदेव स्वीकरोतु गवित्ययमाः प्रथम नियमशरीरं किमर्थं त्यक्तं गवित्ययमाः इत्यादौ दोषो भवति वृषण्वसुः इत्यत्र दोषो भवति इत्यभिप्रायेण प्रथमनियमशरीरं त्यक्त्वा द्वितीयनियमशरीरे गतम् प्रथमं किमर्थं कल्पनीयं तत्र दोषः अस्ति इति द्वितीयनुधावनं किमर्थं कर्तव्यम् उभयं त्यज भाष्यकारैः यदुक्तं तदेव स्वीकुरु बहु सौकर्यमस्ति खलु वयं किं कृतवन्तः मूलं पठित्वा मूलापेक्षया तृतीयं वदति इति इदानीं तृतीयं न वदति भवतेव अधिकमुक्तं मनोरमाकारेण भवता अधिकमुक्तं किमर्थं मया भाष्योक्तमेव स्वीक्रियते तत् त्यक्त्वा भवता नूतनं यत् कल्पितं तत् किमर्थं कल्प्यते इति अहं पृच्छामि अवगतं वा इदमेव प्रतिबन्धी इत्युच्यते प्रतिबन्धी प्रमाणं न भवति प्रतिबन्धी प्रमाणं न भवति परन्तु समाधानं वक्तुं न शक्यते इदानीं भवता किं पृष्टं मह्यं तदेव स्वीकर्तुं शक्यते इति इदं किमर्थं वक्तुं न शक्यते इति मया पृष्टं तावता भवतां मुखविधानं जातं मुखविधानमेव भवति परन्तु वस्तुतस्तु अन्यदेव वस्तुतत्वं तु अन्यदेव वक्तव्यं प्रतिबन्धी इत्यपि वादकथे उपयुज्यते वादकथायाम् उपयुज्यते जिज्ञासा वर्तते अभेदविवक्षायाम् इति अभेदविवक्षायां नाम अनुकार्यम् अनुकरणात् अभेदः इत्यस्मिन् पक्षे शब्दरत्नैः यदुक्तं किञ्चित् भवति पुनः वक्तव्यं शब्दरत्ने व्युत्पत्तिवैचित्र्यात् तदुक्तं व्युत्पत्तिवैचित्र्यं मया ह्यः उक्तं व्युत्पत्तिवैचित्र्यम् अनुकरण अनुकार्ययोः भेदविवक्षा अभेदविवक्षा इति पक्षद्वयम् यदा भेदविवक्षा तदा प्रातिपदिक अर्थवत्वं यदा भेदविवक्षा तदा अर्थवत्वं यदा अर्थवत्वं तदा प्रातिपदिकसंज्ञा सत्यां प्रातिपदिकसंज्ञायां सुबाद्युत्पत्तिः यदा अभेदविवक्षा तदा एतत् सूत्रसम्मत अर्थवत्वं नास्ति इति कृत्वा प्रातिपदिकत्वाभावः इति परन्तु भूसत्तायां भुवो वग्लुण्लिटवः इत्यत्र भुव एकत्र भुवः इति एकत्र भू इति शब्दप्रयोगः वर्तते उभाभ्यामपि शब्दाभ्याम् एके विधे एव प्रत्ययः प्रतीतिः जायमाना वर्तते भूसत्तायाम् इत्युक्तौ भू नाम भूधातुः अत्र भुवः इत्यत्रापि भूधातुः एक एव अर्थश्चेत् एकस्मिन्नेव अर्थे विलक्षण एकत्र सविभक्तिकप्रयोगः एकत्र निर्विभक्तिकप्रयोगे
वैलक्षण्यं बीजं वक्तव्यं तदर्थं भेदपक्षः भेदविवक्षा अभेदविवक्षा इति व्यवस्था कृता लक्ष्यानुसारेण स्वीकर्तव्या भेदविवक्षा नाम का अभेदविवक्षायाम् अर्थवत्वं नास्ति इति यदा उच्यते प्रतीतिर्नास्ति वा अवश्यमस्ति इति कृत्वा भेदविवक्षा नाम मया अयमर्थः ग्रन्थकारेण मया नाम ग्रन्थकारेण अयमर्थः उक्तः भेदविवक्षायां वृत्त्यार्थबोधकत्वम् अनुकरणस्य सर्वत्र अनुकरणस्य अनुकार्यशब्दस्वरूपमेव अर्थः पक्षद्वयेपि अनुकरणस्य अनुकार्यशब्दस्वरूपम् अनुकरणं यदा करोति तदा अनुकार्यरूपं यः अनुकार्यस्य अर्थः यः सः तेन सम्बन्धो नास्ति अनुकार्य शब्दस्वरूपमात्रम् अनुकरणस्य अर्थः इति परन्तु अनुकरणात् अनुकार्यस्य उपस्थितिः यदा भवति तत्र उपस्थापकं सादृश्यमूलिका उपस्थितिर्वा वृत्तिमूलिका उपस्थितिर्वा इति विभागः कर्तव्यः यत्र सादृश्यमूलिका उपस्थितिः सामान्यतः अनुकरणं क्रियते खलु अनुकरणं सादृश्यमूलकमेव क्रियते इदमेव खलु यदा मिमिक्री किं कुर्वन्ति सादृश्यं तथा सः यथा भाषते तथा खलु अनुकरणं सर्वत्र सादृश्यमूलकमेव प्रसिद्धं वृत्तिमूलकम् अनुकरणमिति तु न प्रसिद्धं परन्तु शास्त्रे वृत्तिमूलकमपि सादृश्यं वृत्तिमूलकमपि अनुकरणं स्वीक्रियते इति विशेषः अतः इदमोद विशेषः कः जातः वृत्त्या उपस्थितश्चेत् प्रातिपदिकसंज्ञायाः प्रयोजको जातः कुतः सूत्रे वृत्त्यार्थबोधकत्वमेव अर्थवत्वं वृत्त्यार्थबोधकत्वरूप अर्थवत्वे सत्येव प्रातिपदिकसंज्ञा सत्यां प्रातिपदिकसंज्ञायामेव सुबाद्युत्पत्तिः सादृश्येन अर्थबोधकत्वं यत्र अस्ति तत्र न प्रातिपदिकसंज्ञा यथा प्रातिपदिकसंज्ञा प्रयोजकीभूत अर्थवत्वं नास्ति अर्थवत्वं तु वर्तते प्रातिपदिकसंज्ञा प्रयोजकीभूत अर्थवत्वं तु नास्ति खलु इति कृत्वा अनन्तरं किं पृष्टम् एवं वृत्त्या सादृश्येन अनुकरणेन अनुकार्यं सादृश्येन यत्र उपस्थितं तत्र सादृश्येन उपस्थितस्य अर्थस्य शाब्दबोधे भानं न स्यात् इदं कस्यापि तान्त्रिकस्य न सम्भवम् वृत्त्या अनुपस्थितः अर्थः शाब्दबोधे न भासते यदि वृत्त्या अनुपस्थितोऽपि अर्थः शाब्दबोधे भायात् तर्हि घटशब्दोच्चारणे आकाशादिभानं स्यात् इति तैः आक्षिप्तमस्ति अतः घटशब्देन तु वृत्त्या आकाशः नोपस्थापितः आश्रयत्वेन उपस्थितः इति कृत्वा तद्वारणार्थं वृत्त्या उपस्थितः एव अर्थः शाब्दबोधे भाति इदानीं भवता तु विलक्षणं वृत्त्या अनुपस्थितोऽपि अर्थः सादृश्येन उपस्थितः अर्थः अपि शाब्दबोधे भाति इति स्वीकृतम् इति चेत् अत्र तु मया प्रमाण एतादृश भुवो बुग्लुं लिटोः भूसत्तायाम् इति व्यवहारेण मया कार्यकारणभावस्य व्यवस्था क्रियते अनुगमः क्रियते इति कृत्वा अनुकरणस्थले तावत् यत्र अभेदविवक्षा क्रियते तत्र तु एतात् सादृश्येन उपस्थितस्यापि अर्थस्य वृत्तौ भानं मया अङ्गीक्रियते अङ्गीकर्तव्यमेव भाष्यप्रामाण्य क्षयो दीर्घादिति सूत्रप्रामाण्यं च अस्ति प्रयोगः अस्ति खलु भूसत्तायाम् इत्यपि प्रयोगः अस्ति भुवः इत्यपि प्रयोगः अस्ति उभयोरपि गतिः मया वक्तव्या अतः सादृश्येन उपस्थितस्यापि अर्थस्य मया सर्वत्र न स्वीक्रियते अतः घटशब्दस्थले आकाशस्यापि भानं स्यात् इति आपत्तिः कर्तुं न शक्यते मया केवलम् अनुकरणस्थले एव स्वीक्रियते सर्वत्र न स्वीक्रियते इति कृत्वा इतरत्र दोषोऽपि नास्ति उचितम् तान्त्रिकः नाम तन्त्रं नाम शास्त्रं शास्त्रकाराः इत्यर्थः तन्त्रं नाम तन्त्रं नाम तद् मा चिन्तयतु तन्त्रं नाम शास्त्रं व्युत्पत्तिः तन्त्रशब्दस्य शास्त्रपरत्वं व्युत्पत्तिः कथम् इत्युक्तौ वाचस्पत्यादिशब्दः तन्त्रशब्दः शास्त्रपरः तन्त्रं खलु तन्न प्रष्टव्यं तत् तान्त्रिकं कथं जातम् इति प्रष्टव्यं यत्र तत्र तान्त्रशब्दः कथं प्रयुज्यते इति उदाहरणं वदामि वा उपनिषत् शब्दः अस्ति व्याकरणशब्दः त्रिमुनिव्याकरणम् इत्यत्र खलु उक्तं त्रिमुनिव्याकरणं कौमुद्याम् अवीभावप्रकरणे
संख्यावंश्येन इत्यस्मिन् सूत्रे त्रिमुनिव्याकरणम् इति कथं योजितम्? व्याकरणं न त्रयाणां मुनीनां समाहारः त्रिमुनिव्याकरणं भवति वा? त्रिमुनिव्याकरणमिति कथं योजितम्? प्रतिपाद्यस्य प्रतिपादकस्य प्रतिपाद्य वस्तुना सह अभेदो विवक्षितः। अस्मिन् शास्त्रे यः अंशः प्रतिपाद्यते, यः कर्ता च प्रतिपादयति, तयोः अभेदं स्वीकृत्य विषयस्य यः विषयः यं विषयं प्रतिपादयति स च अभिन्नः इति चिन्तयित्वा त्रिमुनिव्याकरणम् इत्युच्यते। त्रिमुनिव्याकरणम् इत्यस्य अर्थः अस्ति वा? अस्माभिः अत्यन्तं प्रसिद्धं त्रिमुनिव्याकरणं। त्रिमुनि इत्यस्य त्रयाणां मुनीनां समाहारः त्रिमुनि। व्याकरणं नाम शास्त्रं। त्रिमुनि शास्त्रम्। एवं बहुत्र प्रयोगः क्रियते। एकस्तपः, द्विरध्यायी, एकस्तप, एकः पुंलिङ्गः, तपः इति नपुंसकलिङ्गः। एकस्तपः नाम एकेन तपः कर्तव्यम् इत्यर्थे एकस्तपः इति भवति वा? प्रयोगः क्रियते एकस्तपः। द्विः अध्यायी, द्विः नाम द्विवारम् इत्यर्थः, अध्यायी नाम पठति इत्यर्थः। द्विवारं पठनीयं वा द्वाभ्यां पठनीयं वा? तर्हि द्विः एकस्तपः द्विरध्यायी इत्यस्य को अर्थः? एतादृशस्थले अक्षरमर्यादा नालोच्यते। भावे अयम् अपशब्दः एव। एकस्तपः न भवति, एकेन तपः तप्तव्यम् इत्यर्थे एकस्तपः। द्विः अध्यायी नाम द्वाभ्यां मिलित्वा अध्ययनं क्रियते चेत् चिन्तनं। द्विः इति उपलक्षणं। वस्तुतः समूहः द्विः अध्यायः इति किमर्थमुच्यते? समूहः बलवान् खलु, समूहः बलवान् खलु। वयसि युवकानां समूहः अस्ति खलु, समूहे एव कदाचित् दुर्बलो भविष्यति। कथं समूहः बलवान् वा दुर्बलवान्? दुर्बलो वा? समूहः सर्वत्र बलवान् वा? समूहः कदाचित् दुर्बलोऽपि भवति। एका स्त्री अग्रे गच्छति, पुरुषः अपि एके एव पृष्ठे गच्छति चेत् टीचिङ्ग् किमपि न करोति। यदि पुरुषसमूहो वर्तते, एकैव बालिका गच्छति, समूहे अस्य दौर्बल्यम् आगच्छति, अन्या पीडनीया इति। एकैव अग्रे गच्छति, पृष्ठे एकैव पुरुषः गच्छति चेत् अयमपि तूष्णीं भवति, सापि तूष्णीं भवति। अत्र पुरुषसङ्घातः त्रिचतुराः मिलिताश्चेत् किञ्चित् धैर्यविशेषः आगच्छति, तेन किमपि कुर्मः इति दौर्बल्यम् आयाति, मनोदौर्बल्यम् आयाति। अतः सर्वं वस्तु विचित्रमस्ति। सङ्घातः बलवान् इत्यपि सङ्घातस्य बलमपि अस्ति, अयं सङ्घातः निर्बलमपि सम्पादयति, किञ्चित् मनोदौर्बल्यमपि सम्पादयति। इति कृत्वा वस्तुनः स्वभावः स्थिरो नास्ति, स्वभावः परिवर्तते। तदनुसारेण अस्माभिः तद्वदेव इदम् एकस्तपः द्विः अध्यायी इत्युक्तौ तथा द्वाभ्यां मिलित्वा सम्यक् पठ्यते, चिन्तनं बुद्धिः सम्यक् भवति। बहवः इदानीम् अतएव मया उच्यते खलु, रिकार्ड् अस्ति, अतः स्पर्धया विद्यते विद्या, स्पर्धया वर्धते विद्या खलु। वर्धते, वस्तुतः स्पर्धया वर्धते वा? वस्तुतः स्पर्धया वर्धनीयं। कदा स्पर्धया वर्धते विद्यते ज्ञायते वा? विद्यायाः एकं टार्गेट् न स्थाप्यते, नाम विद्यया मया उद्योगः सम्पादनीयः। यदा विचित्रं टार्गेट् अस्ति खलु, तत्र स्पर्धा न वर्धते, असूयैव वर्धते। विद्यया स्पर्धा तदा वर्तते, विद्या विद्यार्थं पठनीया। विद्या केवलं पाण्डित्यार्थं पठनीयं, विद्वत्तार्थं पठ्यते खलु, तदा विद्यया स्पर्धा वर्तते। विद्यया मम डिग्री एव अन्तिमं लक्ष्यम् इति यः पठ्यते, तस्य कदाचित् तस्य अङ्काः अधिकाः, किं परीक्षायाम् अङ्काः तु अस्माकं विलक्षणं भवति। कश्चित् सम्यक् लिखति चेदपि तस्य अङ्काः न लभ्यन्ते, सम्यक् न लिखितवान् तस्यापि तद् भागधेयमस्ति, तद् व्यवस्थानुगुणमस्ति। परन्तु स्पर्धा कुत्र अस्ति? वस्तुतः द्वौ विद्यार्थमेव विद्यां पठतः। अस्माकं गुरुचरणाः वदन्ति, विद्यार्थं किम् अपेक्षते? सम्यक् पठनीयं चेत् किं कर्तव्यम्? उपायान्तरं नास्ति, पठनीयमेव। अत्र उपायान्तरं नास्ति, सम्यक् पठनीयं। मम विद्या आगच्छति, सम्यक् पठनीयं चेत् किं कर्तव्यम् इत्युक्ते उपायान्तरं नास्ति, पठनीयमेव। श्रद्धा एकं वस्तु अपेक्षते। एव परीक्षायाम् उत्तीर्णता, परीक्षायां कार्यकारणभावः खलु। परीक्षातः प्राक् अस्माभिः भगवान् बहु नमस्क्रियते।
नमस्कारेण अङ्काः कथं लभ्यन्ते भो? नमस्कारेण तु पुण्यं खलु लभ्यते। नमस्कारस्य अङ्कयोश्च कार्यकारणभावेव न सिद्धः। किं चिन्तयन्ति? नमस्कारेण पुण्यं लभ्यते, पुण्यवशात् तादृशप्रश्नपत्रम् आगच्छेत् किम् अस्माभिः ज्ञाते एव प्रश्नाः पृच्छेयुः अथवा अस्माकं दुष्टं लिख्यते चेदपि यः शोधकः तस्य परिज्ञानं न भवेत् इत्यादिकमेव अदृष्टं कार्यं करोति। वस्तुतः पठति यः सम्यक् पठति तत्र प्रतिबन्धकराहित्येनैव अदृष्टं कार्यं खलु। अतः कार्यकारणभावः मुख्यः इति कृत्वा विद्या आगन्तव्या इत्युक्तौ सरस्वतीलेश्यम् इत्यादिकं तु अनन्तरं पठनीयम्। एकवारं न गृहीतं, प्रथमवारं पठितं, शब्दरत्नग्रन्थः एकवारं पठ्यते न गृह्यते, किं कर्तव्यं? पुनः पठनीयं। न गृहीतं पुनः पठनीयं, न गृहीतं पठनीयं। नागम्यते इति नास्ति, पञ्चवारं पठन्तु। वयं तदेव न कुर्मः, द्वित्रिवारं पठामः, चतुर्थवारं त्यजामः, पञ्चमवारं षष्ठवारमपि पठन्तु, शब्दरत्नं न अवगम्यते चेत् वदन्तु। शब्दरत्नं यदा गृहीतम्, इदं मया बहुत्र उच्यते, एकः विषयः यद्यपि प्रातः उक्तं खलु, अत्र अस्माकं किमपि दायित्वं नास्ति। इदं पुस्तकं मया रचितं वा, अत्र एकस्मिन्नपि अक्षरे मम अधिकारो नास्ति, भवतामपि अधिकारो नास्ति, परन्तु स्वाराज्यमस्ति। या पङ्क्तिः पूर्वं भवन्तेव स्वयं परीक्षणं कुर्वन्तु। भवतां एका पङ्क्तिरस्ति, पङ्क्तेः योजना न जायमाना वर्तते, दशवारम् आलोचनं कुर्वन्तु, दशवारम् आलोच्य स्वयं ग्रन्थं योजयन्तु, अर्थः स्फुरति खलु। तस्मिन् काले आनन्दो भवति, सः तस्य आनन्दस्य पुरतः स्वाराज्यमपि हीनं भविष्यति। कुतः? अहं पण्डितः, तत् वस्तुतः सः आनन्दः अपेक्षते। स एव विद्यया आनन्दः स एव। कुतः? आचार्यात् पादमादत्ते अहं वदामि, भवतां 25% एव लभ्यते। इदमेव खलु आचार्यात् पादमादत्ते पादं शिष्य स्वमेधया। परन्तु शिष्यं स्वमेधया यत् 25% लभते खलु, तत्र स्वकीयबुद्ध्या यदा वयं पङ्क्तेः योजनां कुर्मः, तत्र यः आनन्दः स एव। तदर्थमेव मया प्रातः श्लोकः एकः उक्तः, अहं तं श्लोकं पुनः पुनः विस्मरामि, तदेव लिखितवान्। किमुक्तं श्लोकः? यद्यप्यत्र गुरोः कृतावपि। समीचीनं। मयापि इदानीम् अचिरादेव अयं श्लोकः दृष्टः, परन्तु मम बहु सम्यक् भाति। यद्यप्यत्र गुरोः कृतावपि ममाप्युद्भावते काचन असम्भूतिः। कुतः? मम गुरुनिन्दायां तात्पर्यं नास्ति, मम तु विषयवाक्ये स्वारस्यं। कश्चन गुरुः व्यक्तिशः तस्य उपरि मम कोपि, यः मां सम्यक् पालयित्वा भोजनादिकं दत्त्वा मां शिक्षितवान्, तस्य उपरि कोपो वा न। मम तु विषयवाक्ये निर्भरः, वाक्ये निर्भरः, बुद्धिः कार्यं करोति। अतएव ग्रन्थकारः वदति, मया यद्यपि खण्डनं क्रियते, भवन्तः मूलं प्रथमं पश्यन्तु। मम तत् मूलपङ्क्तिं दृष्ट्वा मम तादृश भावना जाता। कदाचित् भवतां तद्मूल कश्चन ग्रन्थकर्ता एवं वदति वा, तस्यः खण्डितः मदीयं, अस्माकं भारतीयविज्ञाने एवम् अस्ति, भवन्तः अपि मूलग्रन्थमेव पश्यन्तु। भवतां विलक्षणप्रतिभानं स्यात्, मम खण्डनमपि भवन्तः कर्तुमर्हन्ति। विद्यायां रतिरपेक्षते। एतदर्थं किं कर्तव्यं? पठनीयं पठनीयं पठनीयम्। आचार्यैः इदमेव उक्तम्। अस्माकं गुरुचरणाः प्रायः बहवः प्राचीनाः सन्ति खलु, व्याकरणगुरुचरणाः सन्ति, कोप्पेल सत्यनारायणशास्त्रिणः। मया तेषां काले भवन्तः कथम् अधीतवन्तः? ते प्राचीनास्तु मया एवं कृतम् इति न वदन्ति खलु। अद्य तु स्टेटस् कालः अस्ति इति कृत्वा अस्माभिः यद्यत् कृतं तत्सर्वं स्टेटस् मध्ये स्थापनीयम् इति कृत्वा अभ्यासेव जातः। मया इदं कृतं इति कर्तव्यं, कालस्य अनुगुणं तत्। इदानीं सर्वे वदन्ति, तैः प्राचीनैः स्वकीयधर्मः क्षरति कीर्तनात्, कर्म नैव वक्तव्यम् इति अस्ति। कालानुसारेण केचन भावाः परिवर्तन्ते। तैः वारं वारं मया पृष्टाः, तैः एवम् उक्तं, कौमुदी कथं पठनीया, इत्युक्ते कौमुदीं कथं स्मरन्ति ज्ञायते वा? निद्रायाम् उत्थापयन्तु,
कमपि श्लोकं वदन्तु। अत्र उपशब्दः अस्ति, अत्र उपोधिके च, अत्र उपशब्दः अधिकार्थे वर्तते। पश्य, सूत्रं स्मरन्ति, योजयन्ति। व्याकरणस्य तदेव मुख्यं। भवद्भिः कथं पठितम् इत्युक्तौ मया 30 वत्सरपर्यन्तं प्रातः 3 वादने उत्थाप्यते स्म, प्रतिवादने उत्तिष्ठन्ति स्म, उत्थाय 3 वादनप्रभृति 7 वादनपर्यन्तम् एकस्मिन् दिने पूर्वार्धस्य पारायणं। पूर्वार्धस्य नाम अहिहुण्नित्यारभ्य श्रोत्रार्हन्तीचणैर्गुण्यैः इति पर्यन्तम् एकस्मिन् दिने पारायणम्। एकस्मिन् दिने घण्टापारायणं न, कौमुदी पूर्वार्धः उत्तरार्धः इति द्विविधं खलु, तदा तैः 10 वत्सरपर्यन्तम् अयं पूर्वार्धः एकं दिने, द्वितीयदिने उत्तरार्धः, पुनः पूर्वार्धः, पुनः उत्तरार्धः। एवं यः कौमुदीं पठति तस्य कौमुद्याः विस्मरणं भवति वा? एवं किञ्चित् कालानन्तरं शेखरग्रन्थः स्वीकरोति। कौमुद्याः यदा समीचीनः अभ्यासो जातः, अयं तु 3 उत्थाय पठनं तु आरब्धम्। अतः उत्थाय किं कर्तव्यं? पठनीयं। बहु श्रोतव्यं बहुभिः खलु। उत्थाय अस्माभिः किं कर्तव्यम् इत्युक्तौ एके महान्तः विद्वांसः तैः उक्तम्, उत्थाय अस्माभिः किं कर्तव्यं? प्रायः अद्यत्वे किं क्रियते? सम्यक्। रात्रौ शिरस्समीपे इदं भवति, उत्थाय वाट्सप् स्टेटस् एव पश्यामः, अन्यत्र पश्यामः, फेस्बुक् वा वाट्सप् वा। इदम् उभयं त्यक्त्वा रात्रौ पठनकाले अस्माकं जीवनं बहु व्यापारमयं वर्तते, बहु व्यवहाराः सन्ति। परन्तु यदा स्वपिति पुरुषः, तेन किम् आलोचनीयम् इत्युक्तौ रात्रौ पठनकाले स्वापकालात् प्राक् अवश्यम् एकं पुस्तकं पठनीयं। शास्त्र भवन्तः बालाश्चेत् पठनात् स्वापप्रवृत्तिवेलायाः प्राक् अर्धघण्टां यावत् शास्त्रं पठित्वैव स्वापः कर्तव्यः। तेन किं भवति? भवतां स्वापकाले मनः कीदृशं भवति? शास्त्रचिन्तनमेव। उत्थानानन्तरं झटिति शास्त्रग्रन्थः अर्धघण्टापर्यन्तं वा न्यूनातिन्यूनं 10 निमेषं वा पठनीयम्। कुतः? एतावता कः संस्कारः मनसः आगच्छति? उत्थाय मया उत्थाय प्रतिदिनम् उत्थाय मया किं कर्तव्यं? शास्त्रं पठनीयं। 10 निमेषं, भले आप 10 मिनिट् पठें, केवलं भवन्तः 10 निमेषं यावत् उत्थाय शास्त्रं पठन्तु। परन्तु भवतां मैण्ड् ट्यूनिङ्ग् एव तथा भवति। किं भवति? इदं तु अस्माकम् अनुभवसिद्धम्। उत्थाय मोबैल् द्रष्टव्यम् इति केन अस्माकं कृते अभ्यासः कारितः? विकारं जातं सम्यक् अस्ति इति कृत्वा खलु क्रियते। नाम दिनत्रयं दिनचतुष्टयम् एवं कृतं, पञ्चमदिने स्वयम् अभ्यासो भवति। अस्माकम् इदं नास्ति चेत् निद्रा एव न आगच्छति। भवतामेव न, ममापि एव स एव दोषः, सर्वेषाम् अयमेव दोषः। इदं नास्ति चेत् हस्तादिकं गतमिति तत्र तथा अन्वेषणं क्रियते, तथा पठनम्। अतएव मया मम मदीय कक्ष्या अस्ति, तेनाली कृते यत् छात्राः गच्छन्ति, तेषां पाठः कालः 5:30 प्रातः उत्थाय तेषां निर्बन्धः कृतः, भवन्तः शीघ्रम् उत्तिष्ठन्तु, मामपि उत्थापयन्तु। ते नागच्छन्ति चेत् अहं कति वादने उत्तिष्ठामि? कदाचित् उत्तिष्ठामि, समयः नास्ति इति कृत्वा 5:30 छात्राः आगच्छन्ति। तेन ट्यूनिङ्ग् भवति। अस्माकम् उत्थाय किं कर्तव्यं? पाठः। मनः अत्र लग्नं भवति, मध्ये मध्ये। अतः अस्माकं सन्दंशः, वयम् अस्माकं जीवनं शास्त्रार्थं, तदुपयोगितया इतरो व्यवहारः इति मनसः ट्यूनिङ्ग् कर्तव्यं। तदर्थं निद्रा इदानीं तद्वत् न कर्तव्यम्। अत्यन्तसंयोगे च इत्यस्मिन् भाष्ये मासमधीते इत्यत्र भाष्यकाराः गुरुचरणाः अपि तत् सम्यक् वदन्ति। मासमधीते इति वक्तुं शक्यते, ज्ञायते वा? 31 अद्य 31 रात्रौ 12 वादनात् प्राक् 11:59 मध्ये एकक्षणं पठ्यते। अग्रिममासे 12:1 जातं, तदापि पठ्यते चेत् मासो जातः खलु। निमेषद्वयं पठ्यते चेदपि मासमधीत इति भवति वा न वा? तत् स्वीकृत्य मासमधीते इति भवति वा? तथा न कर्तव्यं। केवलं प्रातः उत्थाय सायं च पठनीयम् इत्युक्तं मध्ये न पठनीयम् इति न कर्तव्यं। अतः प्रातः उत्थाय पठनम् इति मनः ट्यूनिङ्ग् भवति चेत् सर्वदा पठनम् इत्यर्थः। तत्र बहु उपयोगः अस्ति। प्रातः उत्थाय 10 निमेषं अर्धघण्टापर्यन्तं पठन्ति चेत् तत् मनः न त्यजति, इतोपि पठनीयम्। अत्र सन्देहो भवति,
सन्देहो भवति चेत् पठनार्थं मनः तत्र उत्सुकते इति कृत्वा अवश्यं प्रातः उत्थाय पठनीयं रात्रौ निद्रातः प्रागपि पुस्तकम् उद्घाटनीयम् अस्माकम् आदिनं पुस्तकं मध्ये केवलं नाम सर्वं त्यक्त्वा न मध्ये कालेज् भवति तत्र गन्तव्यम् अस्यामवस्थायां बहु व्यापाराः के सन्ति कालेज् गन्तव्यं मध्ये अस्ति चेत् यदा मध्ये मध्ये फस्ट् शो वा सेकेण्ड् शो तत् सर्वं वारयितुं केनापि वारयितुं न शक्यते परन्तु यदि वयं कदाचित् विलम्बेन स्वपिमः तत्रापि अस्माकम् अभ्यासः अयं भवेत् पुस्तकं पठित्वैव अहं स्वपामि उत्थानानन्तरं झडन्तर्ये यस्मिन्नपि वादे शीघ्रम् उत्तिष्ठामि यदि केनचित् कारणेन विलम्बो जातः पुस्तकपठनस्य अभ्यासस्तु न त्यक्तव्यः 10 निमेषं वा यावत् पुस्तकं पठनीयं तद् जीवने अभ्यासं कृत्वा पश्यन्तु अवश्यं तस्य प्रभावस्तु विलक्षणस्तु भविष्यति तृतीयम् अस्माभिः एतादृश संगोष्ठीषु स्वकीयम् अज्ञानम् आविष्कर्तुं सङ्कोचः न कर्तव्यः इदमपि गुरुचरणः वारं वारं वदन्ति एतादृश संगोष्ठीषु परस्परम् अहं किञ्चित् पृच्छामि चेत् इतरे हसन्ति अन्यथा मदीयम् अज्ञानम् आविर्भवति इति विषये कस्यचित् बहवः छात्राः एवं विधाः भवन्ति तेषां विषयः गृह्यते बुद्धौ गच्छति परन्तु प्रष्टुं सङ्कोचं कुर्वन्ति किमर्थम् अहं पृच्छामि चेत् मदीयम् अज्ञानम् आविर्भवति आविष्कृतः सर्वे आत्मानं तु किञ्चित् अधिकं मन्यते तद् अत्यन्तं प्रमादकरम् अत्र चेत् भवन्तः पृच्छन्ति अत्र नाम कक्ष्यासु वा एतादृशसङ्गोष्ठीषु भवताम् अज्ञानं झटिति विनष्टं भवति यत्र वस्तुतः भवतां सः कालः आगच्छति भवतां प्रतिपादनकालः तत्र तु एतादृशसङ्कोचस्य अवसरः एव न लभ्यते अत्र चेत् प्रष्टुं सङ्कोचं कुर्वन्ति तत्र इतोपि सः सङ्कोचः आजन्म अनुवर्तते इति कृत्वा वर्गेषु एवं एतादृशविशेषकक्ष्यासु प्रष्टुं सङ्कोचः न कर्तव्यः अशुद्धं चेदपि दोषः नास्ति अशुद्धं चेत् अत्र वक्तुः परिवर्तनं वक्ता कदाचित् परिवर्तनं कुर्यात् तथा अस्माकं तु मनोभारः गच्छति यदा मनोभारः गच्छति अवश्यम् अस्माकम् अग्रिमविषयग्रहणे सौकर्यं भविष्यति इति कृत्वा मया पृच्छ्यते चेत् ते अन्यथा चिन्तयन्ति यथा पार्श्ववर्तिनः किञ्चित् एवं प्रष्टव्यं चेत् यत्किञ्चित् न प्रष्टव्यं तदपि शिरोवेदनामेव जनयति किञ्चित् अवगम्य प्रष्टुं मनः तथा प्रेरयति पृच्छामः परन्तु पृच्छ्यते चेत् सम्यक् भवति वा न वा कदाचित् अयं तु सङ्कोचः न कर्तव्यः इमं सङ्कोचं यः त्यजति सः अवश्यं तस्य मुखात् प्रथमं मनसः यः भारः सः अपगच्छति धैर्यं वर्धते यस्य धैर्यं वर्धते अवश्यं सः विषयग्रहणं झटिति गृह्णाति इति कृत्वा वर्गेषु अहं छात्रान् बहुवारं प्रोत्साहयामि पृच्छन्तु नाम पाठस्य अवरोधः यथा भवेत् तथा प्रष्टव्यमिति न परन्तु भवताम् अवगमे सति या पृच्छा भवति सा पृच्छा तु भवता मनसि न स्थापनीया अवश्यं प्रष्टव्यं कदाचित् इदानीं पठनकाले आचार्यात् पादमादत्ते इति वन्थर्डि ब्रूमः तत्र अस्माकं विद्वत्ता किमर्थं प्रदर्शनीया विद्वत्तायाः कालस्य अग्रे अस्ति यतः इदानीम् अज्ञाननाशकाले एव खलु ज्ञानं सम्पाद्य अज्ञाननाशनीयम् अतः प्रश्नकरणे सङ्कोचस्तु न कर्तव्यः मनोरमा अज्ञानम् अपगतम् इदानीम् अनुकार्य अनुकरणयोः मध्ये भेदविवक्षा अभेदविवक्षा इति उक्तं तर्हि अभेदपक्षे भूसत्तायाम् इति उक्तं भेदपक्षे भुवः तर्हि अभेदविवक्षायाम् अनुकार्यं किम् अनुकरणं किम् तत् न विद्यते भेदविवक्षायां वा अभेदविवक्षायाम् अनुकरणम् एकमेव अनुकार्यं तदेव अनुकरणं किं भवति इत्यत्र यः भू धातुः सः अनुकार्यः भू इति अनुकरणमेव भुवः इत्यत्रापि अनुकरणमेव अत्र भू इति यः श्रूयते तत् किम् अनुकरणमेव भुवः इति किम् अनुकरणमेव उभयत्रापि अनुकार्यं भवति इति प्रयोगे प्रकृतित्वेन निर्दिष्टः भूरेव अनुकार्यम् उभयत्रापि एकमेव परन्तु अनेन अनुकार्यस्य शब्दस्वरूपस्य उपस्थितिः कथम् इति पृष्टं सादृश्यादुपस्थितिर्वा वृत्त्या उपस्थितिर्वा इति भेदः कल्पितः
तत्र एवं यामि नयन्त्यहानि इत्यत्र आचारे क्विबपि फलमिति या पङ्क्तिः सा नावदति। आचारे तत्र एकं प्रयोजनद्वयं दर्शितं प्रातिपदिकसामान्यग्रहणस्य पूर्वं णिजुक्तः खलु कुमारयति तत्र प्रातिपदिकार्थात्वर्थे बहुलमिष्टवच्च इत्यस्मिन् सूत्रे इति वार्तिकेन तत्करोति तदाचष्टे इति सूत्रेण णिच् प्रत्ययः णिचि सति केन णिच् प्रत्ययः कस्मात् णिच् प्रत्ययः कुमारी शब्दात् णिच् प्रत्ययः परन्तु इदं तु कुमारी शब्दात् तु णिच् प्रत्ययः कुत्रापि नोक्तः प्रातिपदिकात् तु णिच् प्रत्ययः उक्तः अयं प्रातिपदिकत्व सामान्यधर्मपुरस्कारेण प्रवृत्तम् इदं यत् कार्यं वर्तते णिच् रूपं कार्यं प्रातिपदिकत्वरूप सामान्यधर्मपुरस्कारेण प्रवृत्तं कार्यम् इति कृत्वा प्रातिपदिकत्वरूप सामान्यधर्मपुरस्कारेण प्रवृत्तं कार्यमपि लिङ्गबोधकप्रत्ययविशिष्टाद् भवति इति बोधयितुम् एकम् उदाहरणं दत्तं कुमारयति तथा यामिनयन्ति इति यामिनयन्ति इति एकं तु णिच् प्रत्ययस्य द्वितीयं वार्तिकं प्रातिपदिक सर्वप्रातिपदिकेभ्यः क्विब् वा वक्तव्यः इत्यस्य तत्रापि प्रातिपदिकसामान्योद्देशेन प्रवृत्तं क्विब् तद् यामिनी इति शब्दः लिङ्गबोधकप्रत्ययविशिष्टः यद्यपि तस्य प्रातिपदिकत्वं नास्ति असति प्रातिपदिकत्वेपि असत्यामपि प्रातिपदिकसंज्ञायाम् अनया परिभाषया प्रातिपदिकत्व सामान्यधर्मपुरस्कारेण प्रवृत्तं कार्यमपि विशिष्टात् भवति इति कृत्वा तत्रापि सिद्ध्यति उभयोः एकस्य कुमारयति इति यथा तथा यामिनयन्ति अहानि कौमुदीकारस्य किञ्चित् साहित्येपि बलं मम स्वकीयः अभिप्रायः नागेशपङ्क्त्यपेक्षया मनोरमाकाराणां पङ्क्तिषु सौन्दर्यमधिकमस्ति मनोरमा पङ्क्तिः पठ्यते चेत् आनन्दो भवति ततः प्राक्तन तथैव शब्दरत्नपङ्क्तिः पठ्यते चेत् काठिन्यम् अनुभूयते केचित् सरलाः केचित् भाषन्ते चेत् श्रोतुम् अत्यन्तं सौकुमार्यम् अनुभूयते पुनः तत्र यत्र सङ्घाते पूर्वभागपदम् उत्तरस्तु प्रत्ययः तस्य चेत् भवति तर्हि समासस्य एव इति नियमः तत्र यदि उत्तरस्तु प्रत्ययो न विमोच्यते चेत् जन्ममत् इत्यत्र दोषः भवति इति उच्यते पुनः तत्र तद्धितान्तत्वात् प्राप्तिः वर्तते खलु इति आशङ्का क्रियते ततः औपगव इत्यादिः उच्यते तदपेक्षया अत्र परत्वात् समासकृतनियमेनैव तत्र बाधः कर्तव्यः इति वक्तुं न शक्यते नाम तद्धितान्तत्वात् प्राप्तिः वर्तते खलु इति चेत् तत्र वक्तव्यं तेन प्राप्तिः नास्ति इति साधनीयं तदर्थम् औपगव इत्यादि विचारः कृतः तदपेक्षया तत्र तद्धितान्तत्वात् प्राप्तिः वर्तते परन्तु परत्वात् समासकरणनियमेनैव बाधः वक्तव्यः इति वक्तुं न शक्यते वा यथा बहुपटव इत्यत्रापि तथैव उक्तं क्षम्यतां मूलकेनोपदंशम् इत्यत्र कृदन्तत्वात् प्रातिपदिकसंज्ञा प्राप्ता तथा च समासकरणनियमेन व्यावृत्तिरपि प्राप्ता तर्हि किं कर्तव्यमिति प्रश्यति परत्वात् समासकरणनियमेनैव व्यावृत्तिः कर्तव्या इति यथा उच्यते तत्र औपगव इति स्वीकृत्य तत्र औपगव तत्र सङ्घाते पूर्वभागः पदम् इदानीं तद्धितान्तत्वादित्यस्य तद्धितान्तसामर्थ्यादिति वक्तव्यं खलु तद्धितान्तसामर्थ्यादिति वक्तव्यं सः सामर्थ्यं भञ्जयति कुतः यत्र सङ्घाते पूर्वभागः पदम् उत्तरस्तु प्रत्ययो न इति यत्र उच्यते तादृशसङ्घाते यत्र सङ्घाते पूर्वभागः पदं जन्मवान् इत्यत्र पूर्वसङ्घातः पदम् इति व्यावृत्तिः सूत्रे लक्षणे यद् नियमशरीरमुक्तं तस्मिन् नियमशरीरे उत्तरस्तु प्रत्ययो न इति मास्तु इदानीं प्रष्टुः कः आशयः उत्तरस्तु प्रत्ययो न इति मास्तु कौमुद्यां यथा श्रुतमेव अस्तु तर्हि जन्मवान् इत्यत्र व्यावृत्तिः कथं जन्मवान् इत्यत्र अतिव्याप्तिः भवता शङ्किता सा अतिव्याप्तिः कथं वारयितुं शक्यते इति पृष्टे अत्र समासग्रहणकृतनियमेन व्यावृत्तिर्भवति चेदपि तद्धितान्त यतः पुनः तद्धितान्तस्य प्रातिपदिकसंज्ञां विदधाति तत्सामर्थ्यात् तद्धितान्तत्वप्रयुक्तप्रातिपदिकत्वं भवतु नियमेन व्यावृत्तौ सत्यामपि तद्धितान्तत्वप्रयुक्तप्रातिपदिकत्वं भवतु सामर्थ्यात् इत्युक्ते तथा सामर्थ्यं त्वया कल्पयितुं न शक्यते किं भवति औपगवः यत्र अस्य नियमस्य प्रवृत्तिर्नास्ति औपगवः भसंज्ञादिस्थले तत्र तद्धितान्तत्वप्रयुक्तप्रातिपदिकसंज्ञायाः असाधारणं लक्ष्यं लभ्यते इति कृत्वा
जन्मवान् इत्यत्र तथितान्तत्वप्रयुक्तप्रातिपदिकसंज्ञापि प्राप्नोति नियम समासग्रहणकृतनियमेन व्यावृत्तिरपि प्राप्नोति उभयं विरुद्धम् उभयम् एकस्य भावाभावबोधनम् एकः प्रातिपदिकसंज्ञां विदधाति नियमस्तु व्यावर्तयति इदानीं कथं कर्तव्यम् इत्युक्तौ निषेधांशबलीयांसः इति निषेधस्यैव बलवत्वं स्यात् इति शङ्का कृता तदर्थमुक्तं तस्य अपवादत्वं कल्पयामः तत्र अत एव लक्षणे अस्माभिः किं कर्तव्यं यथा निषेधांशबलीयांसः अस्य निषेधमुखेन प्रवृत्तिः निषेधांशबलीयांसः इति कृत्वा अत्र निषेध एव प्रवर्तेत अत्र पूर्वं परम् इति चिन्ता मास्तु सः किं तावदेव चिन्तयति अत्र सामर्थ्यं कल्पनीयं लक्षणे उत्तरस्तु प्रत्ययो न इत्यभावेपि अहं तद्धित जन्मवान् इत्यत्र दोषं वारयामि कुतः यत्र संघाते पूर्वभागः पदम् इति लक्षणमत्र प्राप्तं परन्तु तद्धितान्तस्य पुनः प्रातिपदिकसंज्ञां विदधाति इति कृत्वा तद्धितान्तविषये अयं नियमः न प्रवर्तते इति वदामि इति यदि यः ब्रूयात् तं प्रति उच्यते किमिति भो अत्र एतत् सामर्थ्यं कल्पयितुं न शक्यते औपगवः इति एकं लक्ष्यं पश्यात् तत्र समासग्रहणकृतनियमस्य प्रवृत्तिर्नास्ति यतः तत्र तद्धितसमासाश्च इति तद्धितांशः यः वर्तते सः तत्र प्रवृत्तिचरितार्थो जातः इदानीं सन्देहास्पदम् अत्र नियमः सञ्चारणीयो वा सूत्रं सञ्चारणीयं वा इत्युक्तौ इदानीं उभयोरपि चारितार्थ्यं वर्तते नियमस्यापि कुत्रचित् चारितार्थ्यमस्ति तद्धितग्रहणस्यापि चारितार्थ्यमस्ति यदि तद्धितग्रहणस्य चारितार्थ्यं नास्ति तदा तद्धितग्रहणस्य सामर्थ्यं भवितुमर्हति इदानीं तद्धितग्रहणस्य चारितार्थ्यमस्ति इति कृत्वा सामर्थ्यं क्षीणबलं जातं सामर्थ्यं चेत् क्षीणबलम् उभयोः समत्वमेव अस्ति इति कृत्वा उभयोः समत्वे निषेधः एव प्रबलो जातः निषेधांशबलीयांसः इति अत्र निषेधः एव प्रवर्तेत तद्वारणार्थं किं कर्तव्यं लक्षणे उत्तरस्तु प्रत्ययो न इति वक्तव्यमेव इति व्यवस्थापितं तत्र तु मूलकेनोपदंशम् इत्यत्र तु एवम् एतादृशकृदन्तं नास्त्येव औपगमः असंज्ञा खलु अत्र तु असंज्ञा पदसंज्ञा इति विवेकः अस्ति इति कृत्वा यत्र सञ्जाते पूर्वभागः पदमिति मूलकेनोपदंशम् इत्यत्र तु तादृशी स्थितिर्नास्ति इति कृत्वा तत्र कृदन्तग्रहणसामर्थ्यं कार्यं करोति तत्र भवितुमर्हति इति अनयोर्विवेकः अस्ति अत्र एतादृश पूर्वपक्षं पृष्ट्वैव सोऽपि पूर्वपक्षः आगतः तत्र तु कृद्ग्रहणपरिभाषा अपि सहकारं करोति इति विशेषः जातः ये पृच्छन्ति ते एव गृह्णामः अयमान् सर्वत्र वाक्यार्थो लक्ष्ये वेति च स्थितम् अस्य पश्चात् पंक्ति अस्ति अस्य नैयायिकरीत्या उच्यते तदपि न नैयायिकरीत्या अस्य नाथ नैयायिकरीत्या खलु अहं वदामि सर्वत्र वाक्यार्थो लक्ष्ये वेति च स्थितम् तेन पूर्वविषयः समाप्तः अतः इत्यनेन विषयान्तरम् आरभ्यते अत्र नैयायिकरीत्या उच्यते तदपि न बहुपटवः इत्याद्य सिद्धे अस्य पंक्तेः इदानीं भवतां जिज्ञासा न जाता मम शलाकापरीक्षा जाता भवतु अहं वदामि सः किं पृच्छति वाक्यं शक्तं वा पदं शक्तं वा इति विकल्पे तेन उक्तं वाक्यं शक्तमेव न भवति पदमेव शक्तं नैयायिकः मम तु वाक्यमपि शक्तं तथा वाक्यं शक्तं न भवति चेत् समासोऽपि शक्तो न भवति मम मते समासोऽपि वाक्यमेव वाक्यस्य समासस्य च नैयायिकमते न भेदः इति कृत्वा वाक्ये वाक्यं शक्तमेव नास्ति वाक्यं शक्तं नास्ति इत्यस्य कः अर्थः वाक्यम् अर्थवान् नास्ति इत्यर्थः अर्थवत्वाभावे पूर्वसूत्रेण प्रातिपदिकसंज्ञा न प्राप्ता प्रातिपदिकसंज्ञायाम् अप्राप्तायां प्रातिपदिकसंज्ञार्थं किं क्रियते मया समासग्रहणं क्रियते इति कृत्वा समासग्रहणं विध्यर्थमेव अस्तु कृत्तधितसमासाश्च इत्यस्मिन् सूत्रे समासग्रहण अर्थवत्पदस्य अनुवृत्तिर्नास्ति इति नैयायिकपक्षः उक्तः परन्तु तथा नास्ति मया तु भोः भवता समासे एकार्थी भावः नाङ्गीक्रियते चेत् अहं किं करिष्यामि मम तु एकार्थी भावः अस्त्येव खलु भवन्तः स्वगृहे सन्ध्यावन्दनं न कुर्वन्ति चेत् मम गृहे सन्ध्यावन्दनं तु अस्त्येव खलु अतः मम
तद्वत् भवन्तः एकार्थीभावं कुर्वन्तु मा वा कुर्वन्तु मम तु एकार्थीभावः मदीयभाष्यकारः अवोचत् समासे इति कृत्वा अहम् एकार्थीभावं स्वीकरोमि एकार्थीभावः अस्ति चेत् अर्थो नास्ति इति अहं न स्वीकरोमि नैयायिकः मां प्रति आक्षेपति मया उक्तं मां प्रति आक्षेप्तुं मम तत् सम्मतं नास्ति किं मम समासस्य विशिष्टशक्तिरस्ति एकार्थीभावः अस्ति इति कृत्वा समासः अर्थवान् एव अर्थवत्वात् प्रातिपदिकसंज्ञा कर्तव्यैव इति तथा नास्ति इदं सूत्रं यदस्ति कृत्तथितसमासाश्च इति सूत्रे समासग्रहणं पाणिनिना सूत्रकारेणापि नैयायिकरीत्या कृतमिति चिन्त्यतां नैयायिकरीत्या अस्य सूत्रस्य योजनां करोतु तथा तद्रीत्या आलोच्यते चेत् उत्तरसूत्रे अर्थवत्पदस्य अनुवृत्तिर्मास्तु समासस्य अर्थोऽपि नास्तु इत्येव चिन्त्यताम् इत्युक्तौ तथा वक्तुं न शक्यते अग्रिमां पङ्क्तिं पठतु तद्विशिष्टपरमस्तु अनन्तरं पचतकीत्यादौ अतिव्याप्तेः अनन्तरं किं च एवं कृतग्रहणपरिभाषया मूलकेनोपदंसमित्यादौ अतिव्याप्तिदुर्वारैवेत्यास्तां तावत् इदानीं समीचीनं तेन किं कृतम् इदं सूत्रं भवन्तः वैयाकरणरीत्यैव योजयन्ति कृत्तथितसमासाश्च इति सूत्रे समासग्रहणं नैयायिकरीत्या योजयन्ति नैयायिकस्य तु समासस्य अर्थवत्वं नास्ति अर्थवत्वाभावात् पूर्वसूत्रेण प्राप्तिर्नास्ति विध्यर्थमेव अस्तु इति भो तर्हि विध्यर्थं समासस्य अर्थो नास्ति चेत् मध्ये एकं पदं त्यक्तं भवद्भिः बहुपटवः इति न सिद्ध्येत् इत्युक्तं यदि समासस्य अर्थवत्वं नास्ति इति भवता त्यज्यते तर्हि भवतां समासस्यैव अर्थो नास्ति वा वृत्तिपञ्चकस्यापि अर्थो नास्ति वा इति प्रश्नः पृष्टः अवश्यं त्वया समासस्य अर्थो नास्ति इति वदता त्वया तद्धितान्तस्यापि अर्थो नास्ति इत्येव वक्तव्यं तद्धितवृत्तिरपि वृत्तिरेव तद्धितप्रत्ययोऽपि वृत्तिविषय एव इति कृत्वा तद्धितान्तस्यापि अर्थो नास्ति केवलं प्रकृतेरेव अर्थः इति वक्तव्यं तर्हि बहुपटुः इत्यत्रापि अर्थवत्वं नास्ति इति वक्तव्यं तत्र तु पूर्वसूत्रेण प्रातिपदिकसंज्ञा कर्तुं न शक्यते पूर्वसूत्रेण मया उक्तं खलु पूर्वसूत्रस्य असाधारणं लक्ष्यं बित्थाडबित्था बहुपटुः इति इदानीम् अर्थवान् नास्ति अर्थवच्छब्दस्वरूपं नास्ति इति कृत्वा तेन सूत्रेण प्रातिपदिकसंज्ञा न स्यात् बहुपटुः इति न सिद्ध्यति तदर्थम् अनन्तरं तेन किमुक्तं तद्धितान्तम् अस्तु तद्धितविशिष्टस्य प्रातिपदिकसंज्ञा इत्यर्थं वदतु तद्धितविशिष्टस्य कदाचित् वैशिष्ट्यम् उत्तरत्वसम्बन्धेन कदाचित् वैशिष्ट्यं पूर्वत्वसम्बन्धेन अत्र बहुपटुशब्दे पूर्वत्वसम्बन्धेन इतरत्र सर्वत्रापि उत्तरत्वसम्बन्धेनैव इति वद इत्युक्तौ पचति इत्यत्र अकच् प्रत्ययः यदा क्रियते पचतकी तस्यापि तद्धितविशिष्टत्वम् अस्ति इति कृत्वा मध्यत्वसम्बन्धेन तत् किं स्यात् तस्यापि प्रातिपदिकत्वं स्यात् सत्यां प्रातिपदिकसंज्ञायां तस्मात् सुबुत्पत्तिः स्यात् अतः लक्ष्यसिद्धिर्न भवति इति कृत्वा लक्ष्यविरोधिव्याख्यानं न कर्तव्यम् इत्युक्तम् समाप्तम् भवान् पृच्छतु भवान् तस्मै किमर्थं प्रेरयति भवानेव पृच्छतु संघाते पूर्वभागापदं तस्य चेत् भवत्यर्थसमासस्यैव तु पदे मिलित्वा एव संघातो भवति संघातानां समुदायः तु समुदाय पदे मिलित्वा एव समुदायः भवति तु पदत्वं तु भवत्येव तु तस्य चेत् भवत्यर्थसमासस्य पदः कथं कृतं पूर्वभागः पदम् इति किमर्थं कृतं यदि समुदायो वर्तते पदत्वं तु अस्ति एव समुदायः यः विद्यते समुदायः पदत्वं मिलित्वा एव समुदायः भवति पदसमुदाये एव संघातो भवति तत्त्वः निर्बन्धः अस्ति वर्णसमुदायः संघातो न भवति वा वर्णसंघातः समुदायो न भवति वा राम इत्यत्र अक्षराणां संघातो वर्तते इति वक्तुं न शक्यते वा सः संघातो न भवति वा संघातः पदैरेव मनुष्याणां संघातो न भवति वा वर्णानां संघातो न भवति वा यदि अर्थेषु न वक्तव्यं वर्णानां संघातः अस्ति वा न वा पदं नाम किम् वर्णानां संघातः संघातपदेन पदसमुदायः इत्यर्थः न लभ्यते संघातः वर्णानामपि संघातो भवितुमर्हति पदानामपि संघातो भवितुमर्हति नैयायिकरीत्या उच्यते चेत् प्रकृतिप्रत्ययसंघातः नैयायिक इतर सर्वस्यापि संघातः प्रकृतिप्रत्ययसमुदायसंघातो न भवति वा प्रकृतिप्रत्ययं मिलित्वा एकः संघातो न भवति वा
सङ्घातः इत्येतत् मात्रेण पदमिति अर्थो न लभ्यते पदं सर्वं सङ्घातं स्यात् सा व्याप्तिः पदं यत्र अस्ति प्रथा प्रकृतिप्रत्ययसमुदाय एव खलु परन्तु यत्र यत्र सङ्घातः तत्र तत्र पदत्वं नास्ति परन्तु यत्र यत्र पदत्वं तत्र तत्र सङ्घातः अस्ति विपरीतं व्याप्तिं वदति अर्थवतां समुदायानाम् इति उक्तं नियमे तत्र अर्थवतां समुदायानां नाम यत्र पदानि सन्ति तादृशानि एव ग्राह्यानि वा अर्थवता तत्तु अवश्यं स्वीकर्तव्यः दशदाडिमानि इत्यदि वारणार्थम् अर्थवान् समुदायः इत्यर्थः स्वीकर्तव्यः एव अर्थवतां समुदायोऽपि अवश्यं सिद्ध्यत्येव कुतः इदानीं भवता एवं प्रष्टव्यं दशदाडिमानि षडभूपाः इति वारणार्थम् अर्थवान् समुदायः इत्युच्यते चेत् पर्याप्तं खलु अर्थवताम् अर्थवान् समुदायः इति किमर्थं वक्तव्यं तन्त्रं किमर्थं स्वीकृतं भवद्भिः समीचीनः प्रश्नः प्रष्टव्यश्चेत् तत्र षष्ठ्यन्त समुदाय कर्मधारयस्तु अपेक्षते कुतः अस्माकं विशिष्टशक्तिरस्ति षष्ठी किमर्थः इति पृच्छताम् षष्ठी किमर्थः इति कुतः अर्थवान् समुदायः भवत् इति भवितुम् अवश्यं तद् समुदाये ये घटकाः तेषाम् अर्थवत्वम् अपेक्षते एव खलु अर्थवताम् अर्थवान्यः समुदायः इति किमर्थं वक्तव्यं तत् किमर्थं वक्तव्यम् इति पृष्टे तदर्थमेव शब्दरत्नकारस्य स्वारस्यं गवित्ययमाः इत्यादौ इत्यादिरपि व्यावृत्तिकोटौ आगच्छति इति वक्तुमेव अर्थवतामिति षष्ठ्यन्तपदमपि स्वीकरोति इति शब्दस्य अनितिपरस्यापि इति अनुकरणस्य प्रयोगो वर्तते इति कृत्वा षष्ठ्यन्तसमासघटक अर्थवत्पदस्य स्वातन्त्र्येण प्रयोगार्हवत् इत्यर्थः स्वातन्त्र्येण प्रयोगार्ह अर्थवतां पदानां यत्र समुदायः इति कथनेन एकेन यत्नेन भवता राजकुमारी इति अनेकानि स्थलानि दर्शितानि खलु सर्वोऽपि गतः अर्थवताम् अर्थवान् समुदायः इति एकः नियमः राजकुमारी इत्यत्र दोषं वारयति कवित्ययमाः इत्यादौ व्यावृत्तिं दर्शयति इति भाष्यकारः भवदीयबुद्ध्यपेक्षया शतगुणम् अधिकम् आलोच्य नियमम् उक्तवान् तन्नियमं भङ्क्त्वा यत्र दोषो भवति तादृशं नियमम् उक्त्वा स्वयं परिवर्तयसि तत् किमर्थम् इति पृच्छति अवगतं वा अत्र प्रश्नः भवद्भिः एवं कर्तव्यः समुदायः अर्थवान् इति भवता ज्ञातुम् एकार्थिकः वा अर्थवतां समुदायः अर्थवांश्चेत् अवश्यं तद्घटकपदानाम् अर्थो नास्ति चेत् समुदायः अर्थवान् भवति वा तद्घटकपदानाम् अर्थवत्वाभावे समुदायः कदाचित् अर्थवान् भवति वा चेत् कदाचित् किं स्यात् समुदायः अर्थवान् इत्युच्यते चेत् वर्णसमुदायोऽपि स्वीक्रियः धनम् इति समुदायः अस्ति खलु तदपि समुदाय अर्थवान् समुदायः इत्युक्तौ अर्थवान् समुदायः इत्युक्तौ धनं तद्घटकानाम् अर्थवत्वम् अपेक्षते इति निर्बन्धो न स्यात् वर्णसमुदायं स्वीकृत्यापि कदाचित् ग्रन्थं योजयेत् तथा मास्तु अर्थवताम् अर्थवान् समुदायः इति योजयित्वा दर्शयेत् नैयायिकाः पदे शक्तिं स्वीकुर्वन्ति नैयायिकाः पदे शक्तिं स्वीकुर्वन्ति तथा वैयाकरणाः वाक्ये स्वीकुर्वन्ति पदे न स्वीकुर्वन्ति अथ च मीमांसकाः कुत्र स्वीकुर्वन्ति इति मया न ज्ञातं मीमांसकाः कुत्रापि स्वीकुर्वन्तु कुत्रापि मा स्वीकुर्वन्तु ते वाक्ये स्वीकुर्वन्ति वा न वा इत्येव अस्माकम् अपेक्षते इदानीं सः आक्षेप्ता किं पृच्छति वाक्ये शक्तिर्नास्ति इति खलु नैयायिकः वदति भो वाक्ये शक्तिर्नास्ति इति किमर्थं वदसि वाक्ये वृत्तिर्नास्ति मीमांसकोऽपि वाक्ये शक्तिं स्वीकरोति सः पदे शक्ति तस्य अभिहितान्वयवादः अन्विताभिधानभावः इति विलक्षणः अभिहितान्वयवादे तत्र पदार्थ एव तत्र तेषां विलक्षणः पदम् आगच्छति पदं किं करोति नैयायिकानां मते यत् पदमस्ति श्रुतं पदं तत् शाब्दबोधपर्यन्तं तस्य कारणत्वमस्ति मीमांसकानां मते श्रुतस्य पदस्य किं कार्यं पदार्थम् उपस्थाप्य गच्छति
पदमागच्छति पदमागत्य पदार्थोपस्थापनं कृत्वा तस्य कार्यं जातं गच्छति नैयायिकानां प्रक्रिया तथा नास्ति पदस्य तावत्पर्यन्तं कार्यमस्ति यावत्पर्यन्तं शाब्दबोधः उत्पद्यते तद् कार्यकारणभावविलक्षण अभिहितान्वयवादः सा चर्चैव विलक्षणा ते कुत्र स्वीकुर्वन्ति इति इदानीं चिन्तां मा करोतु तैः वाक्ये लक्षणा स्वीकृता वा न वा वाक्यस्यापि वृत्तिमत्वं प्रसिद्धं वाक्यस्य वृत्तिमत्वं प्रसिद्धम् इति कृत्वा वृत्तिमत्वं मया भवता लक्षणा उच्यते मया शक्तिरुच्यते इत्यर्थः मम एकस्तु संवादः आगतः वाक्यस्य वृत्तिमत्वम् इति मया नूतनं न कल्प्यते एकः तान्त्रिकः इत्युक्तो नाङ्गीकरोति एकः शास्त्रकारः स्वीकृतवान् एव तद्रीत्या मयापि स्वीक्रियते इत्यत्र संवादमात्रं दर्शितं तत्र मीमांसा ग्रन्थप्रतिपादने तस्यां तात्पर्यं नास्ति मया विशिष्टे शक्ति स्वीक्रियते खलु तत्र कश्चन संवादः अस्ति चेत् दृढं भवति खलु तावन्मात्रेण सर्वत्र वही वाक्यार्थो लक्ष्य वेति च स्थितम् इदानीं भवान् अन्यत् प्रश्नं पृच्छति चेत् बृहदारण्यके एकः अस्ति आर्तभागः वा सः याज्ञवल्क्यं बहु प्रश्नान् पृच्छति तथा पृच्छति पृष्ट्वानन्तरं सः अन्ततो गत्वा वदति उत्तिष्ठ त्वं गृहं प्रति आगच्छ गृहं प्रति कुतः यः प्रश्नः कृतः अत्र सभासु इदानीं चिन्तनीयो नास्ति भवान् अधिकमेव प्रश्नं पृष्टवान् इति कृत्वा हस्तं देहि इति हस्तं स्वीकृत्य नीत्वा स्वप्रकोष्ठं नीत्वा याज्ञवल्क्यः स्वप्रकोष्ठं नीत्वा यावदुपदेष्टव्यं तावदुपदिश्य बहिरागतः खलु इतः परं प्रश्नान् न पृच्छामि इति तादृशम् आर्तभागं कृत्वा प्रेषितवान् भवन्तमपि अहं हस्तेन गृहीत्वा प्रकोष्ठं नयामि आरात्रि भवदीय प्रश्नानां समाधानं वक्ष्यामि समीचीनं तथा जिज्ञासुना भाव्यम् अवश्यं जिज्ञासा तु कदापि न त्यक्तव्या जिज्ञासा एव अवश्यं व्युत्पत्तिं दास्यति जिज्ञासा अवश्यं कर्तव्या समीचीनं इदानीं पृच्छतु चाहे पंक्तेः कः कस्य सर्वत्र वाक्यार्थो लक्ष्य वेति एवम् अस्य उक्तम् इदानीं सर्वत्रैव हि वाक्यार्थः यः अस्ति अर्थवादेषु वाक्यार्थः लक्षणापुरस्तर एव तत्र शब्दवृत्त्या मया एका कथापि उक्ता खलु ह्यः देवासुरसङ्ग्रामः तत्र शब्दवृत्त्या यः अर्थः लभ्यते तेन उपयोगो नास्ति तत्र लक्षणया यः अर्थः अभिव्यज्यते इतरे आलङ्कारिकाः किं वदन्ति तत्र व्यञ्जना इति वदन्ति व्यञ्जनां ये न स्वीकुर्वन्ति तेषां लक्षण एव निर्वाहः इति कृत्वा वाक्यं लक्षणया अर्थं बोधयति इत्यत्र विवादः न कर्तव्यः इत्यत्रैव सा कथा अन्या तदर्थं भवता मीमांसा पठनीया अतः भवान् हस्तं ददातु भवन्तं चेन्नै नयामि चेन्नै नीत्वा भवन्तं मीमांसा प्रथमं पाठनीयः भवान् किं पाठनीयः मीमांसा पश्यन्तु अहम् इदमपि वदामि जिज्ञासा कर्तव्या इति समीचीनम् अस्मिन् स्तरे वयं कौमुदीं पठामः सर्वे इदं केचन अङ्गीकुर्वन्ति केचन नाङ्गीकुर्वन्ति परन्तु इदं वयं यस्मिन् स्तरे स्मः तत् स्तरानुसारेणैव प्रश्नाः भवेयुः तत् अत एव इदं मनोरमाकारः अत्र मीमांसापक्षम् उपपादयितुं समर्थो नास्ति वा मनोरमाकारस्य मीमांसा ज्ञानं नास्ति वा इतोपि चत्वारि वाक्यानि अत्र मीमांसायां यद्यदस्ति तत् सर्वं लेखितुं न शक्यते वा न लेखनीयम् इदानीं सन्दर्भे मीमांसा किमर्थं वक्तव्या मया यः अर्थः स्वीक्रियते तादृशः अर्थः अन्योपि स्वीकरोति इति मम संवादः कथं स्वीकरोति इति तमेव पृच्छतु मुझे अगले पूछो अतएव मनोरमाकारेणापि तत्र अर्थः नोक्तः अपेक्षिते नामूलं लिख्यते किञ्चित् नानपेक्षितम् उच्यते अनपेक्षितमपि न वक्तव्यम् इदानीं नापेक्षितं मम संवादः अपेक्षिते भोः तत् कथम् इति कश्चित् पृच्छति चेत् तदा पृच्छामः तत् वस्तुतः तत् कथम् इति ज्ञायते चेत् मनसः सन्तोषो भवति तद् एतद् विचारातिरिक्तविषयतया तद् ज्ञातव्यम् इदानीं तत्र पूर्वसूत्रे अर्थवदिति पदस्य प्रत्युदाहरणं दत्त्वा वदति यत् धनं वनम् इत्यत्र प्रतिवर्णं प्रातिपदिकसंज्ञा मा भूदिति तत्र पुनश्च वदन्ति यत् मास्तु अर्थवत् इति पदग्रहणं तत्र
अर्थवद्ग्रहणे लिङ्गविशिष्ट अर्थवद्ग्रहणे ज्ञानार्थकस्य ग्रहणम् इति कश्चित् अस्ति तेनैव तत्र सम्भवति तर्हि केनचित् उक्तं यत् न सम्भवति यतोहि तस्याः परिभाषायाः विशिष्टरूपोपादानविषयत्वात् तच्च विशिष्टरूपोपादानत्वं आनुपूर्व्यवच्छिन्नमुख्यविशेष्यता प्रयोजकं भवति। तत्र मया प्रश्नः जिज्ञासा वर्तते यत् धनम् इति पदम् अत्र धनम् अस्ति तर्हि आनुपूर्व्यवच्छिन्नमुख्यविशेष्यता प्रयोजकम् अस्ति इति मया चिन्त्यते यतोहि आनुपूर्वी इति कृत्वा धकार अकार नकार अकार मकार इति आनुपूर्व्यवच्छिन्नमुख्यविशेष्यता प्रयोजकं पदं धनम् इति पदं तर्हि न भवितुं शक्यते इति। तत्र केन आपत्तिः धकारमात्रे खलु आपत्तिः क्रियते प्रतिवर्णं समुत्पत्तिः मा भवति आनुपूर्व्यवच्छिन्न विशेष्यताकं किं धनमिति समुदायः आपत्तिस्तु कुत्र वर्णे खलु धकारमात्रात् मा भूत् धकारमात्रात् मा भूत् इति तदपेक्षया अहं भवन्तं योग्यं प्रश्नं पृच्छामि वा इदानीं प्रतिवर्णं समुत्पत्तिर्मा भूत् इति धनं वनम् इत्युच्यते खलु अर्थवत् पूर्वस्मिन् सूत्रे धनम् इति शब्दस्य कः अर्थः अर्थवत् शब्दस्य भवता कः अर्थः उक्तः वृत्त्यार्थबोधकत्वम् इत्यनेनैव इदानीम् प्रतिवर्णम् अर्थो नास्ति वृत्त्यार्थबोधकत्वं प्रतिवर्णं नास्ति इति वक्तव्यम् वृत्त्यार्थबोधकत्वात् प्राक् तत्र पर्युदासेन अधातुः अप्रत्ययः इति पदं वर्तते खलु धातुभिन्नं प्रत्ययभिन्नं तत्र पर्युदासादेव धातुभिन्नः धातुसदृशः अर्थवान् अर्थवत् शब्दस्वरूपम् इति सूत्रे अर्थवत्पदाभावेऽपि अयमर्थो लभ्यते इत्यपि शङ्का कृता इदं स्मर्यते खलु तेन धनं वनम् इत्यादौ व्यावृत्तिर्न जाता वा अर्थवत्पदाभावेऽपि धनं वनम् इत्यादौ व्यावृत्तिर्जाता तर्हि अत एव खलु अर्थवत्पदे अर्थवत् शब्दस्य प्रशंसायां मधुमित्युक्त्वा वृत्त्यार्थबोधकत्वम् इत्यर्थः उक्तः तर्हि अर्थवत् शब्दस्य इदं प्रत्युदाहरणं कथं भवति पर्युदासलब्ध अर्थस्य एव खलु इदं प्रयोजनं तर्हि सूत्रे विद्यमानस्य अर्थवत्पदस्य वृत्त्यार्थबोधकत्वम् इति यद् वृत्त्या अनुपस्थितं सः प्रत्युदाहरणं भवति धनं वनम् इत्यादौ वृत्त्या सादृश्येनापि केनापि अर्थवत्वं नास्ति पर्युदासलब्धस्य एव खलु प्रत्युदाहरणं खलु तदपि प्रश्नस्य प्रश्नः समाधानं न भवति खलु बहुत समीचीनं भवदुक्तं तु तादृश अनुपूर्व्यवच्छिन्न विशेष्यताकत्वं प्रतिवर्णं नायाति तर्हि मतलब आनुपूर्व्यवच्छिन्न मुख्य विशेष्यता प्रयोजकं पदं यदि ध इति भवति चेत् न भवति अत एव न प्रवर्तते इति वर्णमात्रम् आनुपूर्वी विशेष्य किम् उच्यते आनुपूर्व्यवच्छिन्न मुख्य विशेष्यता प्रयोजकत्वं विशिष्टेव खलु अस्ति विशेष्यता इति विशेषण विशेष्यभावः कुत्र आयाति वर्णमात्रे अर्थरहिते नायाति खलु अर्थरहिते विशिष्टरूपोपादानं यत्र तत्रैव इदानीम् आ इति विष्णुपर्यायः अशब्दः अस्ति तत्र विशिष्टरूपोपादानं नास्ति वा आनुपूर्व्यवच्छिन्न मुख्यविशेष्यता कत्वम् इत्युच्यते चेत् मुख्यविशेष्यता प्रयोजकत्वम् अवर्णे कथं विष्णुपर्याये अशब्दे अर्थवत्वमस्ति वा न वा आनुपूर्व्यवच्छिन्न इति तादृश अकारमात्रम् आनुपूर्वी स्वीकर्तव्या तन्मात्रम् आनुपूर्वी इति स्वीकृत्य वक्तव्यम् अतएव मया तत्र एवम् उच्यते अधातुः इत्यत्र पर्युदासादेव अर्थे लब्धे वृत्त्य अर्थवच्छब्दस्य व्यावृत्तिः धनं वनं न धनं वनम् इति व्यावृत्तिः सूत्रे अर्थवत्पदाभावेऽपि व्यावृत्तिर्भविष्यति अर्थवत् शब्दस्य अत एव तत्र किं पूर्वसूत्रे प्रयोजनं नास्ति इति खलु वदति तत्र धनं वनम् इति व्यावृत्त्यर्थम् अर्थवत्पदस्य प्रत्युदाहरणतया न योजनीयम् कुतः तद् उत्तरार्थमिति मनोरमाकारग्रन्थे मनोरमरीत्यैव योजनीयं तदीय बुद्ध्यैव आलोचनीयं खलु शङ्करभगवत्पादाः अपि बौद्धमतखण्डनार्थं बौद्धे प्रविष्टाः तद्रीत्या आलोच्यते चेत् सः ग्रन्थः अवबुध्यते मनोरमा ग्रन्थं यदा पठामः
मनोरमाकारस्य अभिप्रायः कः? शैली का इदं सर्वं ज्ञायते चेत् अवश्यं ग्रन्थः सुलभं गच्छति। पर्याप्तम्। आचार्येभ्यो नैके धन्यवादाः। आचार्याः अस्मान् दिनत्रयं यावत् नैरन्तर्येण स्वज्ञानेन स्ववैदुष्येन च अस्मान् उपाकुर्वन्, अतः एतेभ्यः आचार्येभ्यः केन्द्रीयसंस्कृतविश्वविद्यालय पक्षतः नैके धन्यवादाः समर्प्यन्ते। भवतां मार्गदर्शनं सर्वदा अस्माभिः लभ्येत, इयमपि प्रार्थना क्रियते। यदि भवतामपि वर्गात् परं यदा भवन्तः स्वस्वक्षेत्रे अधीयानाः भवन्ति वा, इदानीम् आचार्यैः सह अस्माकं सर्वेषां परिचयः अभवत्। यदि शङ्काः भवन्ति चेत् भवन्तः दूरवाण्या अपि प्रष्टुम् अर्हन्ति इति तत् विषये चिन्ता नास्ति। आचार्याः अत्यन्तं सहजाः सरलाश्च सन्ति। अस्तु, इदानीम् आचार्यैः सह एकं सामूहिकं चित्रं तत्र मुख्ये द्वारे भविष्यति, अतः वयं यदा सत्रं समाप्य तत्रैव यामः। अस्तु।